यदंघ्रि पद्माश्रित पादरेणु मत्कं शिरः पावयिता तदा वा इत्युत्सुका जिष्णुमुखाश्च लेखाः तं चित्सभेशं प्रभुमाश्रयामि वेदान्तसारं यदादिरूपं विशुद्धविज्ञानवदेकलभ्यं परात्परं हैमवती समाथं श्रीचित्सभेशं भगवन्तमीडे दय्यन्त वेद्यमहिमातिशयार्थबन्धो वैयाग्रपादम् नजर्पित दुग्धसिन्धो गोविन्द पूजित पदव्यघृणापयोधे श्रीचित्सभेशमदेहि करावलम्बम् आकल्पसञ्चितमघम् दहतीति सद्यः प्रासङ्गितम् शिवपदम् सकृदुत्तमेदति ज्ञात्वाप्यपात्रगमिदम् जनुरातनोमि श्रीचित्सभेशमदेहि करावलम्बम् स्वामिन्नतीव दृषितो मम हर्कुरङ्गः त्यक्त्वा भवच्चरणसंस्मृति शर्म नित्यम् भ्रामत्यहो विषयभोगमरीचिकासु श्रीचित्सभेश मम देहि करावलम्बम् आनन्दताण्डवमहर्निशमादरेण सम्पश्यताम् सुकृतिनाम् तव चन्द्रमौळे स्वश्रेयसाम्यनुचरन्ति जगत्यघानि श्रीचित्सभेश मम देहि करावलम्बम् तत्कुञ्चिताङ्घ्रिकमलार्पितचेतनानाम् कारुण्यसान्द्रभवदीय कटाक्षभाजाम् किम् दुर्लभम् भवति नाम जनुष्मताम् भोः श्रीचित्सभेश मम देहि करावलम्बम् श्रीमन्नटेश भगवन् त्वयिचित्सभायाम् नृत्तम् मितन्वति हरिप्रमुखाः प्रदोषे बद्धादराः समुपयन्ति दृक्षवस्त्वाम् श्रीचित्सभेश मम देहि करावलम्बम् शम्भो त्वदीय पदपङ्गज सन्ततोऽघम् ध्यानात्तनिस्थूल सुखोऽहमपात्सकेदः श्याम्बा कदा भगवतः करुणाक्षिलक्ष्यः श्री